श्रीमालोलपञ्चकम्। योगिध्येयं सदानन्दं भक्तानाम् अभयङ्करं मालोलं पुण्डरीकाक्षं संश्रये वरदं हरिं। सर्गस्थितिविनाशानां कर्ता कर्तृपतिः स्वयं मालोलं पुण्डरीकाक्षं संश्रये वरदं हरिं। रमासखं दयापूर्णं सर्वलोकनमस्कृतं मालोलं पुण्डरीकाक्षं संश्रये वरदं हरिं। प्रह्लादवरदं श्रेष्ठं गरुडाद्रिनिवासिनं मालोलं पुण्डरीकाक्षं संश्रये वरदं हरिं। वेदान्तगुरुणा नित्यं सेव्यमानं परं शुभं मालोलं पुण्डरीकाक्षं संश्रये वरदं हरिं। श्रीरङ्गयोगिकृपया प्रोक्तं स्तोत्रमिदं शुभं यः पठेत् श्रद्धया नित्यं सर्वपापैः प्रमुच्यते। इति श्रीमालोलपञ्चकं समाप्तम्।